श्री शनि वज्र पंचर कवचम शिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा शिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा शिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा शिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं
पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः
कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा स्थिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धः कण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु असितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु विप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः
व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्थो सदासनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा।